ऐषमः लोकसभा निर्वाचन समाह्वानमालक्ष्य प्रधानमंत्री नरेंद्र मोदी अद्य उत्तराखण्ड राजस्थानयोः समाचरिष्यति प्रचारम्। अमित शाह तावत् कर्णाटके अथ भाजपेति दलाध्यक्षः जेपी नड्डा मध्यप्रदेशे करिष्यतः प्रचाराभियानस्य समारम्भम्। कांग्रेस दलेन महाराष्ट्र तेलंगाना राज्ययोः कृते कृता प्रत्याशिनां घोषणा। अकोलातः अभयकाशीनाथः कादियां काव्या च वारंगलतः स्पर्धिष्येते। तत्रैव समाजवादी पार्टीति दलेन मेरठ आसने परिवर्तितः स्वीयः प्रत्याशिः। दिल्ली प्रदेशे रक्षामंत्री राजनाथ सिंह अद्य सैन्य कमांडर कॉन्फ्रेंस इति सम्मेलनं सम्बोधयेत्। सुरक्षा सम्बद्धेषु भविष्यगत समाह्वानेषु भविष्यति विचारः। देशे प्रवर्तित नवापराधिक विधिं प्रशंसितवान् मुख्यः न्यायाधीशः डी.वाई. चन्द्रचूडः। उक्तवान् आधुनिक न्याय व्यवस्थायै महत्वपूर्णः अस्ति पदक्रमः। अरविंद केजरीवालस्य निगडनमालक्ष्य प्रवर्तन निदेशालयः अद्य दिल्ली न्यायालये प्रत्युत्तरिष्यति। तत्रैव राउस एवेन्यू कोर्ट इति न्यायालये मनीष सिसोदियायाः कारागृहात् मुक्ति प्रकरणमालक्ष्य भवेत् वादश्रवणम्। इस्राएल देशे अल जजीरा इति वाहिन्याः प्रसारणे प्रतिरोधः। प्रधानमंत्री नेतन्याहू इत्येषः उक्तवान् आतंकी वाहिनीं कथितवान् इस्राएल देशस्य सुरक्षायां क्षतिप्रापणे अथ इस्राएल देशं विरुध्य हिंसोत्पादने आसीत् बृहत्तम भूमिका। अपि च इंडियन प्रीमियर लीग इति प्रतियोगितायां मुम्बै इंडियन्स इति दलस्य अनुक्रमं तृतीयः पराजयः। राजस्थान रॉयल्स इत्येतत् दलेन पराभूतम्। अद्य तावत् रॉयल चैलेंजर्स बेंगलुरु इति दलस्य लखनऊ सुपर जायंट्स इत्येतत् दलविरुद्धं भवेत् स्पर्धा। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ वार्ताः। प्रधानमंत्री नरेंद्र मोदी लोकसभा निर्वाचनाय उत्तराखण्ड राज्ये अद्य तावत् प्रथमां नैर्वाचनिक प्रचारयात्रां कुर्यात्। प्रचारयात्रा एषा नैनीताल ऊधम सिंह नगर लोकसभा क्षेत्रस्य रुद्रपुरे आयोज्यते। तत्रैव च प्रधानमंत्री लोकान् संबोधयेत्। एतस्मात् आसनात् भाजपा दलस्य प्रत्याशी अथ राज्यमंत्री अजय भट्टः निर्वाचने प्रत्याशी अस्ति। तदीयः च कांग्रेस दलीयः प्रतिद्वन्द्वी प्रकाशः जोशी निर्वाचन संगरे सम्मुखमस्ति। उत्तराखण्डे सर्वेषु 5 लोकसभासनेषु मतदानं प्रथमे चरणे अर्थात् एप्रिल मासिके 19 दिनाङ्के भविष्यति। प्रधानमंत्री नरेंद्र मोदी तावत् अद्य जयपुर ग्रामीण लोकसभा क्षेत्रस्य अंतर्गतं कोटपूतली इत्यत्र एकां नैर्वाचनिक प्रचारयात्रां संबोधयेत्। प्रधानमंत्री तत्र भाजपेति प्रत्याशिनः राव राजेन्द्र सिंहस्य समर्थने जनसभां संबोधयिष्यति। लोकसभा निर्वाचनदृशा राजस्थाने प्रधानमन्त्रिणः एषा प्रथमा सभा भवेत्। अवधातव्यं यत् राजस्थान राज्ये लोकसभा निर्वाचनं चरणद्वये भविष्यति। शीर्ष न्यायालयेन वाराणसी स्थिते ज्ञानवापी व्यास गर्भगृहे पूजा प्रकरणम् अवलम्ब्य रोधादेश प्रवर्तनं निराकृतम्। अत्रान्तरे शीर्ष न्यायालयेन यथास्थितेः प्रवर्तनार्थं पक्षद्वयमपि निर्दिष्टम् अस्ति, येन तत्र पूजा अथ नमाज इति विशेष प्रार्थना द्वयमपि आयोजितं स्यात्। अवधेयं यत् ज्ञानवापी व्यास गर्भगृहे पूजां विरुध्य मस्जिद पक्षेण याचिका पञ्जीकृता आसीत्। एतस्मिन् प्रकरणे अपि न्यायालयेन याचिकाकर्ता शैलेन्द्र व्यासः पृष्टः अस्ति। मध्यप्रदेशस्य धारस्थले स्थितस्य भोजशाला परिसरस्य पुरातात्विकं सर्वेक्षणं विरुध्य मुस्लिम पक्षस्य याचिकायां शीर्ष न्यायालयेन वादश्रवणं समाचरितम्। एषा याचिका भोजशाला परिसरस्य पुरातात्विकं सर्वेक्षणपरं शीर्ष न्यायालयस्य आदेशं विरुध्य मुस्लिम संस्थया पञ्जीकृता आसीत्।
अवधेयं यत् इतः पूर्वं न्यायालयेन भोजशाला परिसरस्य पुरातात्विकं सर्वेक्षणं समाचर्य 6 सप्ताहेषु एव प्रतिवेदनं प्रस्तोतुं सर्वेक्षणदलाय आदेशः प्रदत्तः आसीत्। एतदनु मार्च मासस्य 22 दिनाङ्के तत्र पुरातात्विकं सर्वेक्षणम् आरब्धम् आसीत्। एतस्य एव सर्वेक्षणादेशस्य विरोधे मुस्लिमपक्षेण शीर्षन्यायालये याचिका पञ्जीकृता आसीत्। अत्र प्रकरणे शीर्षन्यायालयेन सर्वेक्षणादेशे प्रतिषेधः निराकृतः अथ सर्वेक्षणं यथावस्थमेव सञ्चालयितुम् आदेशः प्रदत्तः अस्ति। उच्चतमन्यायालयेन निर्वाचनेषु वीवीपैट इति चिटिकानां पूर्णगणनापरां पृच्छा याचिकाम् अवलम्ब्य निर्वाचनायोगः केन्द्रप्रशासनं च पृष्टे स्तः। वर्तमानपरिस्थितौ वीवीपैट चिटिकाभिः चितेषु केषुचित् 5 मतदातृयन्त्रेषु सत्यापनं भवति। सामाजिक कार्यकर्ता अथ च अधिवक्ता अरुणकुमार अग्रवालः याचिकायाम् उक्तवान् यत् यदि वीवीपैट चिटिकानां युगपत् सत्यापनं करिष्यते तर्हि प्रत्येकस्मिन् लोकसभा क्षेत्रे गणनायै अधिकाधिकाधिकारिणः योजनीयाः भविष्यन्ति अथ पूर्णं सत्यापनं 5-6 वा होरासु भविष्यति। याचिकायां कथितं यत् प्रशासनेन 24 लक्ष संख्याकानि वीवीपैट यन्त्राणि क्रीतानि सन्ति, येभ्यः प्रायः 5,000 कोटि रूप्यकाणि व्ययीकृतानि सन्ति। परं तथापि प्रायः 20,000 वीवीपैट यन्त्राणां चिटिकाः एव सत्यापिताः भवितुम् अर्हन्ति। एतस्मिन् प्रकरणे अग्रिमं वादश्रवणं मे मासस्य 17 दिनाङ्के भविष्यति। मदिरा नीतिगत भ्रष्टाचार प्रकरणे दिल्ल्याः मुख्यमंत्री अरविंद केजरीवालः कारागृहात् मुक्तिं नैव प्राप्तवान्। भ्रष्टाचारेण सम्बद्धं धनाशोधन प्रकरणम् आलक्ष्य केजरीवालः गतदिने प्रवर्तन निदेशालयस्य न्यायालयसमक्षं प्रस्तुतं गतः, यः राउस एवेन्यू इति न्यायालयेन एप्रिल मासस्य 15 दिनाङ्कं यावत् न्यायिक निग्रहणे सम्प्रेषितः अस्ति। न्यायालयेन कथितं यत् केजरीवालः परिपृच्छा प्रसंगे नैव सहयोगं करोति, प्रत्युत भ्रमम् एव उत्पादयति। तावत् केजरीवालः प्रवर्तन निदेशालयस्य निगडनं विरुध्य याचिकां पञ्जीकृतवान् आसीत्। एतस्मिन् प्रकरणे एप्रिल मासस्य 3 दिनाङ्के वादश्रवणं भविष्यति। ततः पूर्वं परम् अद्य प्रवर्तन निदेशालयः न्यायालये प्रत्युत्तरं प्रदास्यति। अवधेयं यत् मुख्यमंत्री अरविंद केजरीवालः प्रवर्तन निदेशालयेन मार्च मासस्य 21 दिनाङ्के निगडितः आसीत्। भारतीय जनता पार्टी दलस्य राष्ट्रियः प्रवक्ता सुधांशुः त्रिवेदी अरविंद केजरीवालम् उद्दिश्य अवदत् यत् भ्रष्टाचारस्य पुरातनारोपिणः केजरीवालस्य संरक्षणाय समक्षम् आयान्ति अथ सर्वे भ्रष्टाचारिणः मिलित्वा परस्परं सहयोग प्रदर्शनपराः जनसभाः कुर्वन्तः सन्ति। स्वघोषित कट्टर ईमानदार दिल्ली के मुख्यमंत्री श्री अरविंद केजरीवाल जी के समर्थन में भ्रष्टाचार के पुराने आरोपियों और पुराने गुनाहों में आबद्ध रहे तमाम राजनीतिक दलों ने उनका समर्थन किया था। न्यायालय ने जो निर्णय सुनाया है वो तथ्यात्मक आधार पर है। तथ्यात्मक आधार पर दिल्ली के मुख्यमंत्री श्री अरविंद केजरीवाल जी को 15 दिन की न्यायिक हिरासत में भेजा गया है। तत्रैव भारतीय जनता पार्टी दलस्य नेत्री शाजिया इल्मी इत्येषा उक्तवती यत् कश्चन समयः आसीत् यदा अरविंद केजरीवालः सर्वचोरान् विरुध्य युध्यति स्म, परं दुःखविषयः अस्ति यत् अधुना सर्वे चोराः भ्रष्टाचारिणः च केजरीवालस्य रक्षणं कामयन्ति। हम लोग सब इकट्ठा होते थे, केजरीवाल जी लहराते थे वो फर्रे सबूतों के और कहते थे निकलो बाहर मकानों से, जंग लड़ो बेईमानों से। पहले लड़े थे गोरों से, अब लड़ेंगे चोरों से। और वही चोर आपने देखे जिनको कहते थे वो चोर, जिनके खिलाफ सबूत लेकर वो पर्चे लहराते थे, चार्जशीट लेके घूमते थे, वो सारे के सारे चोर जिनको केजरीवाल जी चोर कहते थे और हम सब उनके साथ थे, वही सारे चोर उनके बचाव में कल उतरे। सामान्य निर्वाचनेभ्यः पूर्वं कांग्रेस दलाय काचित् सहायता उद्घोषिता अस्ति।
केन्द्र प्रशासनेन उच्चतम न्यायालये कथितं यत् आगामि लोकसभा निर्वाचन कारणेन ऐषमः जुलाई मासपर्यन्तं प्रायः 3.5 कोटि रूप्यकाणाम् आयकर पृच्छा सम्बन्धे कांग्रेस दलं विरुध्य किञ्चिदपि दण्डात्मकं कार्याचरणं न करिष्यते। सॉलिसिटर जनरल इति महान्यायवादी तुषारः मेहता इत्यसौ केन्द्र प्रशासन परतया न्यायालये इमां सूचनाम् उपस्थापितवान्। भारतीय जनता पार्टी इति दलस्य मुख्यालये घोषणापत्र समितेः विशेषोपवेशनं रक्षामन्त्रिणः अथ एतद्दलस्य वरिष्ठनेतुः राजनाथसिंहस्य अध्यक्षतायां ह्यः सम्पन्नताङ्गतम्। एतस्मिन् उपवेशने राजनाथसिंहं समेत्य 8 केन्द्रीयमन्त्रिणः 3 मुख्यमन्त्रिणः च उपस्थिताः आसन्। तत्र 47,200 यावत् क्रियमाणायै मार्गदर्शिकायै दलस्य प्रशासनस्य च भूमिकाम् आलक्ष्य सर्वे स्वीयान् परामर्शवान् उक्तवन्तः। इतः पूर्वं 16,900 संख्याकानि चलच्चित्रवाहनानि देशे निर्गतानि आसन्। 3,000 विधानसभासनासु शताधिकेषु च नगरेषु बुद्धिजीविभिः सह उपवेशनानि कृतानि आसन् यत्र एते स्वकीयान् अभिप्रायान् सूचितवन्तः। एतदतिरिच्य मिस्ड कॉल इति किञ्चित् अभियानमपि आचरितं गतम्, येन पादोन 4 लक्षं परामर्शाः संकलितं गताः। सहैव नमो ऐप इत्येतेन तन्त्रांशेन अपि भाजपादलेन 70,000 परामर्शाः प्राप्ताः। भाजपेति दलस्य वरिष्ठः नेता पीयूष गोयलः उपवेशने संसूचितवान् यत् एतेषु प्राप्तेषु परामर्शेषु विचाराय समित्या समयः काङ्क्षितः। उपवेशनं च पुनः भविष्यति। प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे अत्यन्तं गभीरतया प्रति विषयं विचारः करिष्यते इति। केन्द्रीय अन्वेषणाभिकरणस्य स्थापना दिवसावसरे ह्यः नवदिल्ली स्थिते भारत मण्डपम् इत्यत्र आयोजिते 20तमे डीपी कोहली स्मृति व्याख्याने भारतस्य मुख्य न्यायाधीशः धनञ्जय यशवन्तचन्द्रचूडः उक्तवान् यत् संसदि पारितं गताः अपराधविषयकाः नूतनविधयः अत्यन्तं महत्त्वपूर्णाः सन्ति। विधित्रयम् अपि आधुनिकभारतीय न्यायव्यवस्थायै महत्त्वपूर्णः पदक्षेपः अस्ति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।